श्री दुर्गा सप्तशतीन्द रात्रि सूक्तम् अस्य सूक्तस्य कुशिकरुषिः रात्रिर्देवता गायत्री छन्दः श्रीजगदाम्बा प्रीत्यर्थे सप्तशती पाठादौ जपे विनियोगः रात्रिव्यख्यदायतीपुरु देव्याक्षभिः विश्वा अधिश्रियोदित ओर्वप्रा अमर्त्यानिवतो देव्यूद्वतः ज्योतिषा बाधते तमः निरुःस्वसारमस्कृतोशसं देव्यायती अपेदुहासते तम नो अद्य यस्या वयं नितेयामन्न वृक्षे न वसतिं वया निग्रामासो अविक्षतानि पद्वन्तो निपक्षिणः निश्येनासश्चिदर्तिनः या वया वृक्ष्यं वृकम् यवयास्तेन मूर्मे अथा सुतरा भव उपमापेऽपिषत्तम कृष्णं व्यक्तमस्तित उशरुणीव यातय गा इवाकरं वृणीष्व दुहितर्दिव रात्रिस्तोमं न जिग्युषे श्रीचण्डिकाध्यानम् ओम् बन्धूककुसुमाभासाम् पञ्चमुण्डाधिवासिनीम् स्फुरश्चन्द्रकलारत्नमुकुटां त्रिनेत्रां रक्त पीनोन्नतघटस्तनीम् पुस्तकम् चाक्षमालाम् च वरम् चाभयकम् क्रमात् दधतीम् नित्यमुत्तराम् न्यायमानिताम् या चण्डी मधुकैटभादिदलनी या महिषोन्मूलिनी या धूम्रेक्षणचण्डमुण्डमथनी या रक्तबीजाशनी शक्तिः शुंभ दैत्यदलनी या सिद्धिधात्री परा सा देवी नवकोटिमूर्तिसहिता मां पातु विश्वेश्वरी